प्रवर्तकान् तदेव लग्नं सुदिनं तदेव दाताबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे तेऽग्निजुगं स्मरामि यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र सेवितयो भूतिर्भवानीधर्मधर्मम उदयं सकलकल्याणं भाजनं मित्रदायते पुरुषस्तमदं नित्यं सदा वितरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलं तेषां हृदिस्थो भगवान् मङ्गलामं भूजो भूजो नमाम्यहम् चक्रहस्तं दुतशङ्करक्रं पीताम्बरं दर्शितपादपद्मं हस्तध्वजेनास्थितपारिजातं श्रीभूतमेतं भज वेङ्कटेशं श्रीलक्ष्मीनारायणाभ्यां नमः श्रीभूलीलासमेतश्रीनिवासस्वामिनः श्रीरामचन्द्रपरब्रह्मणे नमः अनन्तगरुडविश्वक्सेन आचार्याल्वारेभ्यो नमः समस्तभक्तपरिवारेभ्यो नमः सर्वेभ्यः श्रीवैष्णवेभ्यो महाभागवतेभ्यो नमो नमः इति नमस्कारं कुर्यात् अनंताय नमः गोविंदाय नमः हस्तो वृक्षाय ओम केशवाय नमः ओम नारायणाय नमः ओम माधवाय नमः ओम गोविंदाय नमः ओम विष्णवे नमः ओम वरदूधराय नमः ओम त्रिविक्रमाय नमः ओम वामनाय नमः ओम श्रीधराय नमः ओम ऋषिकेशाय नमः ओम पद्मनाभाय नमः ओम दामोदराय नमः ओम शंकरजनाय नमः ओम वासुदेवाय नमः ओम प्रद्युम्नाय नमः ओम अनिरुद्धाय नमः ओम पुरुषोत्तमाय नमः ओम अदोक्षराय नमः ओम अनंताधनाय नमः प्रणवत्सपरब्रह्मऋषिः परमात्मा देवता दैवी गायत्री छन्दः प्राणायामे विधियोगः పని ఉంటే దారి ఇస్తారు కదా नाराजने प्रवर्तन्ते नाराजने प्रलीयन्ते एतद्दुग्भेदशिरोजोधीते ॐ मदरिच्यो नाराजनः ब्रह्मा नाराजनः शिवश्च नाराजनः चक्रश्च नाराजनः कालश्च नाराजनः दिशश्च नाराजनः विदिशश्च नाराजनः अधश्च नाराजनः ऊर्ध्वश्च नाराजनः अन्तर्बहिश्च नाराजनः नाराजनये वेदगुं सर्वं यद्भूतं यच्च भव्यं निष्कलङ्को निरञ्जनो निर्विकल्पो निराख्यात शुद्धो देवजेको नारायणः नद्वितीयोऽस्ति कश्चित् य एवं वेद तविष्णुरेव भवति तविष्णुरेव भवति ओमित्यग्रे व्याकरेत् नम इति पश्चात् नारायणायेत्युपरिष्टात् ओमित्येकाक्षरं नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याक्षरं पदं नम टेङ्काय कोट्टंడి टेङ्काय कोट्टि నీరు వేద్దాం ज्ञानगणं तस्मात्तडिदाभमात्रं ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो वधुसूदनो सर्वभूतस्तमेकं नारायणं भगवतो विकटाक्षमाला कल्याणमावहतु मे कमलालयाय प्राप्तं बलं प्रथमदत्तर्यत्प्रभावान् प्रियापदेत्तरिहमन्धर्मीक्षणार्थं मन्दारसञ्चनकरहरय कन्यकायाः Om
தலை கொதை மதிவந்து கண்டடுப்பா தேகாதே உட்கொண்டு சிறுமலை பதிவாங்கா குழந்தை கண்ணர்கள் பசுகள் நீங்காதே சிவம் நிறைந்தேரோ என்பாவாய் அருளை ஒன்றுடி கைதரலே அருளுக்கும் முகந்த விடாட்டே மூடுமுதல் தவறும் போதனை கரந்தோ வாயில் மாயனை கண்ணவனவரை வாய்நாள் வாய் மனத்தினால் சிந்திக்கா ஓய பிள்ளையும் முகதவானிதனமும் தீயனில் பூஜாவும் திருப்பேரோரெம்பாவாய் புலிடம் சிறுநகரகான் மூலையின் கோயில் வெள்ளரின் சின்னம் வேறகம் श्रीवल्लभेति वरदेति दया परेति भक्तप्रियेति भवनुन्नतोभिदेति नावेति नागशयनेति जगन्निवासेति आलापनं प्रतिपदं कुरु मे मुकुन्द जयतु जयतु देवो देवकी नन्दनोऽयं जयतु जयतु कृष्णो वृष्णवंशं प्रदीपः मुकुन्द मूर्धागणपतये भवन्तमेकान्तमियन्तमर्थम् आदिस्वस्तचरणारविन्दे भवे भवे मेस्तु भगवत्प्रसादात् नामं वन्दे कुम्भीपाकं कुर्मविनले नारकं नापनेतुं रम्या रामामृतमन्त्रं भावे भावे भवने भावयेयं भवन्तम् आस्था कर्मेण स्मृते नैव नामोपभोगे यद्भव्यं भवतु भगवन् पूर्वकर्मानुदारविन्दौ चरणं ते शरणे चिन्तयामि कृष्णात्वदीय पदपङ्कजमग्नराधः अद्वैतमे सुधर्मानसराजहंसः प्राणप्रयाण समये శక్తి ముకుందమాల ఇది ఎవరు చెప్పరు అసలు ముకుందమాల చదవని కూడా ఎవరు చెప్పరు ఈ ఏరియాలో మా గుళ్ళో తప్ప ఎక్కడ చదవరు ఏ టైంలో ఎక్కడైతే ప్రతినిత్యము ముకుందమాల పారాయణ చేయబడుతుందో అక్కడ కన్నన్ పెరుమాడు ఉంటాడు అక్కడే ఉంటాడు ఆయన నాకు చాలా ఇష్టమైన స్తోత్రం అందువల్ల మీరు అందరూ కూడా చక్కగా ఇంట్లో వంట చేసే ఈ నెలే కాదు ఎప్పుడు చదువుకుంటూ ఈ నెలే కాదు ఎప్పుడు చదువుకుంటూ ఉండండి. అది తెలుగులో కొన్ని అక్షరాలు రావు తెలుగులో ఉన్నాయి కానీ సంపూర్ణ సకాలమైన వర్షాలు రైతులందరూ కూడా పంటలు బాగా పండడం వాళ్ళంతా కూడా ఆరోగ్యం ఉంది. ఇది తిరుప్పావయాల ఉపయోగం. ముకుందమాల వల్ల ఏం ఉపయోగం అంటే మన ఇంట్లో ఎప్పుడు కృష్ణుడు తిరగాలంటే ముకుందమాల చదువుకోండి. ఇక ఇది తెలుగే ఉంది. प्रचोदयात् निरञ्जनाय विद्महे निराभासाय धीमहि तन्नः श्रीनिवासः प्रचोदयात् महादेव्यै विद्महे विष्णुभक्त्यै धीमहि तन्नो लक्ष्मीं प्रचोदयात् धनुर्धरायै विद्महे सर्वसिद्ध्यै धीमहि तन्नो धरा प्रचोदयात् महादेव्यै विद्महे श्रीभूषक्त्यै धीमहि तन्नो नीला प्रचोदयात् देवदेवस्य अनन्तभोगोऽस्तु देव्याः अनन्तानन्तभोगोऽस्तु भद्रशैलाभिरामं वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चनः वेङ्कटेशतमो देवो न भूतो न भविष्यति श्रियःकान्ताय कल्याणनिधये हृदयेऽर्दिनः श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलं शतमानं भवति शतायुः पुरुषस्यतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति अनुयोर्धं पत्युः आचन्द्रार्कं मनोवाञ्छा फलसिद्धिरस्तु ज्ञापतिपाधरमुज्ज्वला गन्तव्यापरी भूजात् साहिलोकहितैषिधि श्रीमन्नस्तिरङ्गस्य यमनुपद्रमा अनुदिनं संवर्धया श्रीमन्नस्तिरङ्गस्य यमनुपद्रमा अनुदिनं संवर्धया नमः श्रीशैलनाथाय कुन्तीनगरजन्मने प्रसादलब्धपरमप्राप्य कैङ्कर्यसारिणे श्रीशैलेशदयापात्रं दे भक्त्यादिगुणार्णवम्